लम्वा परमोपकारमिदम् त्वेकम् पशूनां पते पश्यन् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् रक्षितुम् सर्वामर्त्यपलायनौषधमतिज्वालाकरम् भीकरम् निक्षिप्तं गरलं गलेन गिलितम् नोदीर्ण मेवग्र सकमराति भयद चेल कथम या दृष्ट किुतक किं पक्वज भूफल जिह्वायात सिुटि कंठ देशे भूता किं ते नीलमणिर्विभूषणमयम् शम्भो महात्मन् वद नालम् वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणम् मादृशाम् ककिम् लब्ध्यते कावा मुक्तिरितक्कुतो भवति चे किम् प्रार्थनीयं तदा किम् ब्रूमस्तवसाह पशुपते कस्यास्ति शम्भो भव धैर्यं चेद्रुशमात्मन चाने कथं लभ्यते ब्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं प्रपञ्चम् लयन् पश्यन् निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयप्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो